श्रीगणेशाय नमः। श्रीनारायणस्तोत्रम्। ॐ नमः तेजः प्रसवित्रे बृहते व्ययतेजसे तेजस्विभ्यो व्ययतेजः प्रदात्रे ब्रह्मणे नमः। यस्य गावो भूरिशृङ्गा आयासो भान्ति वर्षणे एषनीषु तदीशेषु यस्य भ्राज्योन्मयं ययुः। नमो भ्राजिष्णवे तस्मै गोमते गोप्रसारिणे वृद्धमोद्राविणे दिव्यासाय देवाय ते नमः। प्रकाशयित्रे संराजे स्वप्रकाशकृणे नमः। नमो भावित्रिविप्राय ज्ञानप्रबोधसूरिणे नमः श्राणविधातस्ते नम आत्मसदात्मने नमो राजिष्णवे दिव्यन् सप्तभाजनुदायिने नमो भौमाय रक्ताय नमो दिव्याय विद्युते नमः सूर्याय चोग्राय नमो हिरण्मयाय ते नमः खानेय सद्भेम्ने नम उदर्य तेजसे नम उडुपभावाय नमो यावत् प्रभात्मने नमः कार्यस्वरूपाय नमः कारणरूपिणे हिरण्मयाय देवाय ब्रह्मणे परमात्मने। त्वं सृष्टा त्वं पोषयित्वा संहर्तापि त्वमेव वै त्वमेव परमं तेजस् तेजस्विनां दिग्गजं सदा तेजः प्रधानेन रक्ष मां परमेश्वर। चक्षुष्मन्तश्च यावन्तो भजिष्यन्ते प्रभा प्रभुं त्वमेव भगवान् भावान् प्रभावाश्च प्रभास्वरः त्वमेव नेत्रवान् त्राता मत्त्राता चावनीश्वरः। महश्चक्षुः स्वर्गचक्षुर्भुवश्चक्षुस्त्वमेव हि भौमचक्षुः सर्वचक्षुश्चक्षुषां चक्षुषे नमः। ॐ ॐ ॐ भूर्भुवः स्वस्तत् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इति मन्त्रं तु यः कोऽपि जपे ध्याये तदन्तितः हिरण्मयः परो देवः साक्षाद्याति तदग्रतः। अयुतं जापनात् तस्य स्वयं सूर्यो महान् प्रभुः वरदो भवते तस्य भगवत्वं ददाति च। दिव्यं करोति तच्चक्षु हृदघाटयति चान्तरम् उत्तेजयति चात्मानं सम्पादयति ब्रह्म तत्। तस्मात् ध्यानपरो भूत्वा जपे स्वश्रेयसे सदा स्तोत्रं सूर्यकृतं सोपास्त्यर्थं हिरण्मयस्य वै। श्रीमहाविष्णुस्तोत्रम्। गरुडगमन तव चरण कमलमिह मनसि लसतु मम नित्यं मनसि लसतु मम नित्यं मम तापमपाकुरु देव मम पापमपाकुरु देव। जलज नयन विधि नमुचि हरण मुख विबुध निवत पद पद्म मम तापमपाकुरु देव मम पापमपाकुरु देव। भुजग शयन भव मदन जनक मम जनन मरण भयहारिन् मम तापमपाकुरु देव मम पापमपाकुरु देव। शंख चक्र दुष्ट दैत्य हर सर्वलोक शरण मम तापमपाकुरु देव मम पापमपाकुरु देव। अगणित गुण गण अशरण शरणद विदलित सुर रिपु जाल मम तापमपाकुरु देव मम पापमपाकुरु देव। भक्तवर्यमिह भूरि करुणायै पाहि भारती तीर्थं मम तापमपाकुरु देव मम पापमपाकुरु देव। श्री विष्णु रक्षा स्तोत्रम्। अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ओरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूता वेताल गृहराक्षसान् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमोतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हरदिग्विष्णुः पद्मकिञ्जलकसन्निभः आग्नेयामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभापायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देह मव्या दामोदरो हरिः। एवं सर्वत्र निश्चित्रं नाम द्वादश पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। एवं रक्षां विधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरेर्मन्त्र वर्गेष्वेवं विधिरमतः। ॐ नमः तेजः प्रसवित्रे बृहते व्ययतेजसे तेजस्विभ्यो व्ययतेजः प्रदात्रे ब्रह्मणे नमः। यस्य गावो भूरिशृङ्गा आयासो भान्ति वर्षणे ईशनीषु तदीशेषु यस्य भ्राज्योन्मयं ययुः। नमो भ्राजिषणवे तस्मै गोमते गोप्रसारिणे हृद्रमोद्राविणे दिव्यासाय देवाय ते नमः। प्रकाशयित्रि संराजे स्वप्रकाशकृणे नमः। नमो भावित्रिविप्राय ज्ञानप्रबोधसूरिणे नमः श्राणविभास्तस्ते नम आत्मसदात्मने नमो राजश्रवे दिव्यन् सप्तभाजनुदायिने नमो भौमाय रक्ताय नमो दिव्याय विद्युते नमः सूर्याय चोभ्याय नमो हिरण्मयाय ते नमः खानेय सद्भेम्ने नम उदर्य तेजसे नम उडुपभावाय नमो यावत् प्रभात्मने नमः कार्यस्वरूपाय नमः कारणरूपिणे हिरण्मयाय देवाय ब्रह्मणे परमात्मने। त्वं सृष्टा त्वं पोषयित्वा संहर्तापि त्वमेव वै त्वमेव परमं तेजस्विनां दिग्गजं सदा तेजः प्रदानेन रक्ष्य मां परमेश्वर। चक्षुष्मन्तश्च यावन्तो भजिष्यन्ते प्रभा प्रभुं त्वमेव भगवान् भावान् प्रभावाश्च प्रभास्वरः त्वमेव नेत्रमान् त्राता मत्त्राता च वनीश्वरः। महश्चक्षुः स्वर्गचक्षुर्भुवश्चक्षुस्त्वमेव हि भौमचक्षुः सर्वचक्षुश्चक्षुषां चक्षुषे नमः। ॐ ॐ ॐ भूर्भुवः स्वस्तद् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इति मन्त्रं तु यः कोऽपि जपे ध्याये तदन्त्रितः हिरण्मयः परो देवः साक्षाद्याति तदग्रतः। अयुतं जापनात् तस्य स्वयं सूर्यो महान् प्रभुः वरदो भवते तस्य भगवत्त्वं ददाति च। दिव्यं करोति तच्चक्षु हृदघाटयति चान्तरम् उत्तेजयति चात्मानं सम्पादयति ब्रह्म तत्। तस्मात् ध्यानपरो भूत्वा जपे स्वश्रेयसे सदा स्तोत्रं सूर्यकृतं सोपास्त्यर्थं हिरण्मयस्य वै। श्रीमहाविष्णुस्तोत्रम्। गरुडगमन तव चरण कमलमिह मनसि लसतु मम नित्यं मनसि लसतु मम नित्यं मम तापमपाकुरु देव मम पापमपाकुरु देव। जलज नयन विधि नमुचि हरण मुख विबुध निवत पद पद्म मम तापमपाकुरु देव मम पापमपाकुरु देव। भुजग शयन भव मदन जनक मम जनन मरण भयहारिन् मम तापमपाकुरु देव मम पापमपाकुरु देव। शंख चक्र दुष्ट दैत्य हर सर्वलोक शरण मम तापमपाकुरु देव मम पापमपाकुरु देव। अगणित गुण गण अशरण शरण दविदलित सुर रिपुजाल मम तापमपाकुरु देव मम पापमपाकुरु देव। भक्तवर्यमिह भूरि करुणायै पाहि भारती तीर्थं मम तापमपाकुरु देव मम पापमपाकुरु देव। ॐ श्री गणेशाय नमः। श्रीनारायण स्तोत्रम्। ॐ नमः तेजः प्रसवित्रे बृहते व्ययतेजसे तेजस्विभ्यो व्ययतेजः प्रदात्रे ब्रह्मणे नमः। यस्य गावो भूरिशृङ्गा आयासो भान्ति वर्षणे ईशनीषु तदीशेषु यस्य भ्राज्योन्मयं ययुः। नमो भ्राजिषणवे तस्मै गोमते गोप्रसारिणे हृद्रमोद्राविणे दिव्यासाय देवाय ते नमः। प्रकाशयित्रि संराजे स्वप्रकाशकृणे नमः। नमो भावित्रिविप्राय ज्ञानप्रबोधसूरिणे नमः श्राणविधातस्ते नम आत्मसदात्मने नमो राजश्रवे दिव्यन् सप्तभाजनुदायिने नमो भौमाय रक्ताय नमो दिव्याय विद्युते नमः सूर्याय चोभ्याय नमो हिरण्मयाय ते। नमः खानेय सद्भेम्ने नम उदर्य तेजसे नम उडुपभावाय नमो यावत् प्रभात्मने नमः कायस्वरूपाय नमः कारणरूपिणे हिरणमयाय देवाय ब्रह्मणे परमात्मने। त्वं सृष्टा त्वं पोषयित्वा संहर्तापि त्वमेव वै त्वमेव परमं तेजस् तेजस्विनां दिग्गजं सदा तेजः प्रदानेन रक्ष मां परमेश्वर। चक्षुष्मन्तश्च यावन्तो भजिष्यन्ति प्रभा प्रभुं त्वमेव भगवान् भावान् प्रभावाश्च प्रभास्वरः त्वमेव नेत्रवान् त्राता मत्त्राता च वनीश्वरः। महश्चक्षुः स्वर्गचक्षुर्भुवश्चक्षुस्त्वमेव हि वामचक्षुः सर्वचक्षुश्चक्षुषां चक्षुषे नमः। ॐ ॐ ॐ भूर्भुवः स्वस्तत् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इति मन्त्रं तु यः कोऽपि जपे ध्याये तदन्वितः हिरणमयः परो देवः साक्षाद्याति तदग्रतः। अयुतं जापनात्तस्य स्वयं सूर्यो महान् प्रभुः वरदो भवते तस्य भगवत्त्वं ददाति च। दिव्यं करोति तच्चक्षु हृदघाटयति चान्तरम् उत्तेजयति चात्मानं सम्पादयति ब्रह्म तत्। तस्माद्ध्यानपरो भूत्वा जपे स्वश्रयसे सदा स्तोत्रं सूर्यकृतं सोपास्त्यर्थं हिरणमयस्य वै। श्रीमहाविष्णुस्तोत्रम्। गरुडगमन तव चरण कमलमिह मनसि लसतु मम नित्यं मनसि लसतु मम नित्यं मम तापमपाकुरु देव मम पापमपाकुरु देव। जलज नयन विधि नमुचि हरण मुख विबुध विमुत पद पद्म मम तापमपाकुरु देव मम पापमपाकुरु देव। भुजग शयन भव मदन जनक मम जनन मरण भयहारिन् मम तापमपाकुरु देव मम पापमपाकुरु देव। शंख चक्र दुष्ट दैत्य हर सर्वलोक शरण मम तापमपाकुरु देव मम पापमपाकुरु देव। अगणित गुण गण अशरण शरण विदलित सुर रिपुचाल मम तापमपाकुरु देव मम पापमपाकुरु देव। भक्तवर्यमिह भूरि करुणायै पाहि भारती तीर्थं मम तापमपाकुरु देव मम पापमपाकुरु देव। श्री विष्णु रक्षा स्तोत्रम्। अथवा केशवाद्येस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरू त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूता वेतालगृहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमोतसन्निभः ऊर्ध्वमिन्देवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हरदिवि विष्णुः पद्मकिञ्जलकसन्निभः आग्नेयामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः पदश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः स बाह्याभ्यन्तरे देह भव्या दामोदरो हरिः। एवं सर्वत्र निश्चिद्रं नाम द्वादश पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। एवं रक्षां विधायाथ दुर्धर्षो जायते नरः सर्वेषु न हरेर्मन्त्र वर्गेष्वेवं विधिरमतः। ॐ नमः तेजः प्रसवित्रे बृहते व्ययतेजसे तेजस्विभ्यो व्ययतेजः प्रदात्रे ब्रह्मणे नमः। यस्य गावो भूरिशृङ्गा आयासो भान्ति वर्षणे ईशनीषु तदीशेषु यस्य भ्राज्योन्मयं ययुः। नमो भ्राजिष्णवे तस्मै गोमते गोप्रसारिणे वृत्तमोद्राविणे दिव्यासाय देवाय ते नमः। प्रकाशयित्रे संराजे स्वप्रकाशकृणे नमः। नमो भावित्ति विप्राय ज्ञानप्रबोधसूरिणे। नमः श्राणविधातस्ते नम आत्मसदात्मने नमो राजश्रवे दिव्यन् सप्तभाजनुदायिने नमो भौमाय रक्ताय नमो दिव्याय विद्युते नमः सूर्याय चोग्राय नमो हिरण्मयाय ते नमः खानेय सद्भीम्ने नम उदर्य तेजसे नम उडुपभावाय नमो यावत् प्रभात्मने नमः कार्यस्वरूपाय नमः कारणरूपिणे हिरणमयाय देवाय ब्रह्मणे परमात्मने त्वं सृष्टा त्वं पोषयित्वा संहर्तापि त्वमेव वै त्वमेव परमं तेजस्विनां दिग्गजं सदा तेजः प्रदानेन रक्ष मां परमेश्वर चक्षुष्मन्तश्च यावन्तो भजिष्यन्ते प्रभा प्रभुं त्वमेव भगवान् भावान् प्रभावाश्च प्रभास्वरः त्वमेव नेत्रवान् त्राता मत्त्राता चावनीश्वरः महश्चक्षुः स्वर्गचक्षुर्भुवश्चक्षुस्त्वमेव हि भौमचक्षुः सर्वचक्षुश्चक्षुषां चक्षुषे नमः। ॐ ॐ ॐ भूर्भुवः स्वस्तद् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इति मन्त्रं तु यः कोऽपि जपे ध्याये तदन्त्रितः हिरण्मयः परो देवः साक्षाद्याति तदग्रतः अयुतं चापना तस्य स्वयं सूर्यो महान् प्रभुः वरदो भवते तस्य भगवत्त्वं ददाति च दिव्यं करोति तच्चक्षु हृदघाटयति चान्तरम् उत्तेजयति चात्मानं सम्पादयति ब्रह्म तत् तस्मात् ध्यानपरो भूत्वा जपे स्वश्रेयसे सदा स्तोत्रं सूर्यकृतं सोपास्त्यर्थं हिरण्मयस्य वै श्रीमहाविष्णुस्तोत्रम्। गरुडगमन तव चरण कमलमिह मनसि लसतु मम नित्यं मनसि लसतु मम नित्यं मम तापमपाकुरु देव मम पापमपाकुरु देव। जलज नयन विधि नमुचि हरण मुख विबुध निवत पद पद्म मम तापमपाकुरु देव मम पापमपाकुरु देव। भुजग शयन भव मदन जनक मम जनन मरण भयहारिन् मम पापमपाकुरु देव मम पापमपाकुरु देव। शंख चक्र दुष्ट दैत्य हर सर्वलोक शरण मम तापमपाकुरु देव मम पापमपाकुरु देव। अगणित गुण गण अशरण शरणद विदलित सुर रिपुजाल मम तापमपाकुरु देव मम पापमपाकुरु देव। भक्तवर्यमिह भूरि करुणायै पाहि भारती तीर्थं मम तापमपाकुरु देव मम पापमपाकुरु देव।